सवैरच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभूता अग्निरो भूमिदक्षिणः सोमपावतः सोमः पुरुषित्पुरुषत्तमः विनयो सत्यसतो दासादष्टात्मनापतिः जीवो विनीतासाक्षी मुकुन्दो मिदविक्रमः अम्बो निधिरनन्दात्मा महोतलिशरवन्दनः अजो महार्गस्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो निर्वाणं देशं कन्या सत्युशान्तो विष्टाशान्तिपरायणं प्रियस्तोत्रं सुनिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिरामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुनाहविधिः सत्कवि सदा सद्भूति सत्परायणः सुरशैलश्रेष्ठ श्रीनिवास सुवर्णवर्णो हेमाङ्गो वराङ्गच्छन्दनाङ्गतिः वीरामिशून्यो कृदाचेतरः अमानीमानतो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधामेधजोधन्य सत्यमेधाधराधरः तेजो विशो दुर्धरः सर्वशस्त्रप्रताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशुद्धो